निपतिताम् उद्धरन्तीं वसुन्धरां महादंष्ट्रां महाकायां नमाम्युन्मत्तभैरवीं मुसलासिलसद्घण्टाहलोद्यत्कर पङ्कजां गदावरदसंयुक्तां वाराहीं नीरदप्रभाम् महार्णवे निपतिताम् उद्धरन्तीं वसुन्धरां महादंष्ट्रां महाकायां नमाम्युन्मत्तभैरवीं मुसलासिलसद्घण्टाहलोद्यत्कर पङ्कजां गदावरदसंयुक्तां वाराहीं नीरदप्रभाम् महार्णवे निपतिताम् उद्धरन्तीं वसुन्धरां महादंष्ट्रां महाकायां नमाम्युन्मत्तभैरवीं मुसलासिलसद्घण्टाहलोद्यत्कर पङ्कजां गदावरदसंयुक्तां वाराहीं नीरदप्रभाम् महार्णवे निपतिताम् उद्धरन्तीं वसुन्धरां महादंष्ट्रां महाकायां नमाम्युन्मत्तभैरवीं मुसलासिलसद्घण्टाहलोद्यत्कर पङ्कजां गदावरदसंयुक्तां वाराहीं नीरदप्रभाम् महार्णवे निपतिताम् उद्धरन्तीं वसुन्धरां महादंष्ट्रां महाकायां नमाम्युन्मत्तभैरवीं मुसलासिलसद्घण्टाहलोद्यत्कर पङ्कजां गदावरदसंयुक्तां वाराहीं नीरदप्रभाम् महार्णवे निपतिताम् उद्धरन्तीं वसुन्धरां महादंष्ट्रां महाकायां नमाम्युन्मत्तभैरवीं मुसलासिलसद्घण्टाहलोद्यत्कर पङ्कजां गदावरदसंयुक्तां वाराहीं नीरदप्रभाम् महार्णवे निपतिताम् उद्धरन्तीं वसुन्धरां महादंष्ट्रां महाकायां नमाम्युन्मत्तभैरवीं मुसलासिलसद्घण्टाहलोद्यत्कर पङ्कजां गदावरदसंयुक्तां वाराहीं नीरदप्रभाम् महार्णवे निपतिताम् उद्धरन्तीं वसुन्धरां महादंष्ट्रां महाकायां नमाम्युन्मत्तभैरवीं मुसलासिलसद्घण्टाहलोद्यत्कर पङ्कजां गदावरदसंयुक्तां वाराहीं नीरदप्रभाम् महार्णवे निपतिताम् उद्धरन्तीं वसुन्धरां महादं
महादंष्ट्रां महाकायां नमाम्युन्मत्तभैरवीं मुसलासिलसद्घण्टाहलोद्यत्करपङ्कजां गदावरदसंयुक्तां वाराहीं नीरदप्रभाम् महार्णवे निपतितां उद्धरन्तीं वसुन्धरां महादंष्ट्रां महाकायां नमाम्युन्मत्तभैरवीं मुसलासिलसद्घण्टाहलोद्यत्करपङ्कजां गदावरदसंयुक्तां वाराहीं नीरदप्रभाम् महार्णवे निपतितां उद्धरन्तीं वसुन्धरां महादंष्ट्रां महाकायां नमाम्युन्मत्तभैरवीं मुसलासिलसद्घण्टाहलोद्यत्करपङ्कजां गदावरदसंयुक्तां वाराहीं नीरदप्रभाम्